गुरुभ्यश्च ग्रहेभ्यश्च मया बद्धोऽयमञ्जलिः प्रसन्नमनसस्ते मे सत्यां कुर्वन्तु भारती। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। महाभाष्यस्य पाठः। ह्यः अस्माभिः व्याकरणाध्ययनस्य प्रयोजनानि दृष्टानि। तर्हि एतावत्सु प्रयोजनेषु सत्सु अवश्यं व्याकरणमध्येतव्यम् इति तु सिद्धम्। तर्हि व्याकरणाध्ययनं कर्तव्यं चेत् तत्र शासनं शास्त्रं किञ्चित् अपेक्षितं भवति। अतः शब्दानुशासनं निर्मातव्यमस्ति इति सिद्धम्। तर्हि शब्दानुशासनं कर्तव्यम् इति एतावदस्माभिः प्राप्तमस्ति। अद्य दिने पाठे शब्दानुशासनं कथं रूपेण करणीयं, तत्र साधुशब्दाः वक्तव्याः वा असाधुशब्दाः, अनन्तरं शब्दस्य ज्ञाने धर्मः भवति वा प्रयोगेन वा, स्वरूपं किमस्ति, शासनस्य शब्दानुशासनस्य स्वरूपं कथमस्ति इत्येते विषयाः अद्य अस्माभिः चिन्त्यन्ते। तत्र प्रथमः प्रश्नः, शब्दानुशासनं करणीयम् इति यदा प्राप्यते तदानीं शब्दानाम् उपदेशः कर्तव्यः अथवा अपशब्दस्य उपदेशः कर्तव्यः अथवा उभयोर्वा उपदेशः कर्तव्यः इति प्रश्नः। शब्दानुशासनम् इदानीं कर्तव्यं, किं शब्दोपदेशः कर्तव्यः, आहोस्विद् अपशब्दोपदेशः, आहोस्विद् उभयोपदेशः इति। एवं तर्हि इति आरभ्यते। एवं तर्हि इत्युक्ते एवं तर्हि इति शब्दः सम्प्रति इत्यस्मिन् अर्थे वर्तते। अनन्तरम् आहोस्वित् इति आहो इति शब्दस्य प्रयोगः अस्ति। आहो उताहो किमुत इति विकल्पार्थकम् एतत् सर्वम्। स्विति इति एकः शब्दः तत्र पठितः अस्ति। स्वित् इति शब्दः प्रश्नार्थे वितर्के वा। अतः किमत्र शब्दोपदेशः कर्तव्यः अथवा अपशब्दोपदेशः अथवा उभयोरप्युपदेशः कर्तव्यः इति प्रश्नः प्राप्तः। तत्र किं करणीयम् इति पृष्टे अन्यतरोपदेशेन कृतं स्यात् इति उत्तरं वदति। अयि भोः, प्रश्नस्तु त्रिविधः पृष्टः। शब्दोपदेशः, अपशब्दोपदेशः, उभयोपदेशः इति त्रिविधः प्रश्नः पृष्टः। तर्हि अन्यतमोपदेशेन कृतं स्यात् इति खलु वक्तव्यम्। अन्यतमस्य उपदेशः कर्तव्यः इति खलु वक्तव्यमासीत्। किमर्थम् अन्यतरोपदेशेन कृतं स्यात् इति वदति इत्युक्ते, अन्यतम अत्र अन्यतरशब्दस्य प्रयोक्तुः भाष्यकारस्य एकं वा शब्दोपदेशः अथवा अपशब्दोपदेशः, उभयोपदेशस्तु न करणीयः इत्ययमर्थः प्रथमपङ्क्त्या एव अवगम्यते। अन्यतर उपदेशेन कृतं स्यात्। यतोहि द्वयोरेकस्य विभागे विभज्योपपदे तत्र तरप्रत्ययः विधीयते। तर्हि उभयोरेकः इति वक्तुं तरः। तर्हि अत्र उभयोः उपदेशयोर्मध्ये एकोपदेशेन कृतम् अर्थात् विनिगमनरहितत्वात् तत्र सिद्धम् इत्यर्थः। कृतं स्यात्, सिद्धं स्यात् इति उत्तरं प्रयच्छति। कथं सिद्ध्यति? अन्यतर उपदेशेन कथम् इष्टसिद्धिर्भवति इति पृष्टे, तद्यथा भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। लोके अयं दृष्टान्तः गृह्यते। भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। इदं भक्षणीयम् इति कथनेन अन्येषां भिन्नानां भक्षण अभावः अवगम्यते। यथा पञ्चनखाः भक्ष्याः, पञ्चनखवन्तः पञ्चप्राणिनः भक्षणयोग्याः इति पञ्चसु एव भक्षणनियमः क्रियते। तेन किं ज्ञायते? पञ्चभक्षाः नक्ष्याः इत्यनेन पञ्चभिन्नाः पञ्चनखाः न भक्षणीयाः इत्ययमर्थः अवगतो भवति। तस्मात्
शब्दोपदेशः क्रियते चेत् अवगम्यते एते शब्दाः साधवः इतः अन्ये सर्वे असाधवः शब्दाः इत्यवगम्यते। अतः अथ पञ्चपञ्चनखाः भक्ष्याः इत्युक्ते गम्यते एतत् अतः अन्ये अभक्ष्याः इति। अथवा एवं वा कृतं स्यात् अभक्ष्यप्रतिषेधेन च भक्ष्यनियमः। अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यो ग्राम्यसूकरः इत्युच्यते। तर्हि ग्राम्यकुक्कुटः ग्राम्यसूकरश्च भक्षणयोग्यो न भवति इति कथनेन अयमर्थः अवगतो भवति यत् आरण्यः भक्षणयोग्यो भवति इति। अतः एवमेव अपशब्दोपदेशः यदि कृतः स्यात् इमे शब्दाः अपशब्दाः इति। तर्हि अपशब्दज्ञानानन्तरम् अवगम्यते य इमे अस्माभिः पठिताः अपशब्दाः ततः अन्ये सर्वेपि शब्दाः ते प्रयोक्तव्याः इत्यवगम्यते। तस्मात् अन्यतर उपदेशेन शब्दोपदेशेन वा अथवा अपशब्दोपदेशेन वा कृतं स्यात् इष्टं सिद्धं स्यात्। अतः यथा लोके भक्ष्यनियमेन अभक्ष्यप्रतिषेधः अथवा अभक्ष्यनियमेन भक्ष्यस्य प्राप्तिः अभक्ष्यप्रतिषेधेन भक्ष्ये नियमः तद्वत् तथा इहापि यदि तावत् शब्दोपदेशः क्रियते गौः इत्येतस्मिन् उपदिष्टे गम्यते एतत् गावी गोणी गोता गोपोतलिका इत्येवं सर्वेपि अपशब्दाः इमे गौः इत्येष एव शब्दः इत्यवगम्यते। अथवा यदि गावी गोणी गोता गोपोतलिका इत्येवमादयः इमे अपभ्रंशाः इति यदि अस्माभिः पाठ्यते तर्हि अवशिष्टः गौः इति अयं शब्दः इत्यवगम्यते। तस्मात् अन्यतर उपदेशेन एकं वा शब्दोपदेशः अथवा अपशब्दोपदेशेन वा कृतं स्यात् इष्टं सिद्धं स्यात् इत्युच्यते। अतः तत्र शशक शल्कली गोधा खड्गी कूर्मश्च पंचमः इति तत्र श्लोकः। अतः एते पञ्चपञ्चनखाः भक्षणयोग्याः इतः अन्ये अभक्ष्याः। पञ्चपञ्चनखाः भक्ष्याः इत्यत्र ते पञ्चप्राणिनः एते शशकः शल्कली गोधा खड्गी कूर्मश्च पंचमः इति कूर्मपर्यन्ताः पञ्च। शशकः नाम शशरुः धातुकः एकः मृगविशेषः। शल्कली इत्युक्ते शल्यकः कण्टकवराहः। गोधा इत्युक्ते गोधिका यः मृगविशेषः यत्किमपि वस्तु दृढं गृह्णाति पूर्वं युद्धादिषु अपि उपयुक्तो भवति स्म। खड्गी इत्युक्ते खड्गमृगः। कूर्मः इत्युक्ते कच्छपः। एते पञ्चपञ्चनखाः भक्ष्याः इतः अन्ये सर्वे अभक्ष्याः इत्यवगम्यते। ततः परम् इदानीं प्रश्नः अस्तु शब्दोपदेशो वा अपशब्दोपदेशो वा कर्तव्यः तर्हि शब्दोपदेशं कुर्मो वा अपशब्दोपदेशं कुर्मो वा इति प्रश्नः। किं पुनरत्र ज्यायः ज्यायशब्दः प्रशस्यः इत्यस्मिन् अर्थे किं पुनरत्र प्रशस्तम् इति प्रश्नः। लघुत्वात् शब्दोपदेशः शब्दोपदेशः प्रशस्तो भवति। कथमस्य शब्दोपदेशस्य प्राशस्त्यम् इति चेत् तत्र विशेषः वर्तते। कारणद्वयेन शब्दोपदेशस्य प्राशस्त्यं सम्पादयति भाष्यकृत्। प्रथममस्ति लघुत्वात् शब्दोपदेशः इति शब्दोपदेशस्य लघुत्वेन रूपेण प्राशस्त्यसम्पादनम् अथवा इष्टान्वाख्यानं भवति इत्यनेन वा प्राशस्त्यसम्पादनम्। कथं लघुत्वात् शब्दोपदेशः कर्तव्यः लघीयान् शब्दोपदेशः गरीयान् अपशब्दोपदेशः। कथं शब्दोपदेशस्य लघुत्वम् अपशब्दोपदेशस्य गरीयस्त्वम् इत्युक्ते एकस्य शब्दस्य बहवः अपभ्रंशाः। यथा गौः इत्यस्य कृते गावी गोणी गोता गोपोतलिका इत्येवमादयः बहवः अपभ्रंशाः। अत्र समाप्तिर्नास्ति। मया यावन्तः ज्ञायन्ते तावद् मया उच्यते। इतोपि शतशः अपभ्रंशाः भवितुमर्हन्ति। यथा गौः इति इदानीं वक्तव्यमस्ति सास्नादिमत्पिण्डकथनार्थं प्रयुज्यमानस्य गो इति शब्दस्य स्थाने यः कश्चन अन्यः शब्दः प्रयुज्यते सः सर्वः अपभ्रंशः एव भवति। यथा वा
अश्वः अश्वः इति शब्दद्वयमस्ति। अश्वः इति अयं शब्दः अपि साधुशब्दः, अश्वः इति शब्दोऽपि साधुशब्दः। कथं साधुशब्दः? अश्वत्वजातिं वक्तुं यः हये प्रयुज्यमानः सः अश्वशब्दः साधुशब्दः। अश्वः इत्युक्ते मदीयं न, आत्मीयो न इति ज्ञातिधन आत्म आत्मीयार्थे वर्तमानस्य श्वशब्दस्य नञ् समासेन प्रयुज्यमानः अश्वशब्दोऽपि साधुशब्दः। परन्तु अश्वत्वं प्रवृत्तिनिमित्तं स्वीकृत्य अर्थात् हयं बोधयितुं यः प्रयुज्यते अश्वशब्दः स तु असाधुशब्दः इति। यः यस्मिन् अर्थे प्रयोक्तव्यः तं त्यक्त्वा अन्यः सर्वः अपि शब्दः असाधुशब्दः एव भवति। तस्मात् सः सर्वः अपभ्रंशः इत्येव कथ्यते। अपभ्रंशशब्दस्य असाधुशब्दः इत्यर्थः। तस्मादिदानीं कः उपदेशः कर्तव्यः इति पृष्टे लघुः अयं शब्दोपदेशः। अपभ्रंशाः बहवः, एकस्य शब्दस्य कोटिः अपभ्रंशाः। तर्हि कथम् अपशब्दोपदेशः कर्तुं शक्येत? तस्मात् सः अत्यन्तं गरीयान् भवति, अतः अपशब्दोपदेशः न कर्तव्यः इति। अतः लघुत्वात् शब्दोपदेशः एव कर्तव्यः। द्वितीयमप्यस्ति अस्माकं व्याकरणाध्ययनं किमर्थम् इत्युक्ते साधुशब्दज्ञानार्थम्। साधुशब्दज्ञानार्थं प्रवृत्तं प्रति अपशब्दज्ञानं कारयित्वा शब्दज्ञानकारणापेक्षया साधुशब्दाः एव साक्षात् उच्यन्ते चेत् तद् इष्टसिद्ध्यर्थकं भवति, इष्ट अन्वाख्यानं खल्वपि भवति। इष्टं किं? साधुशब्दज्ञानं। तर्हि साधुशब्दज्ञानार्थं प्रवृत्तं प्रति साधुशब्दाः एव पाठ्यन्ते इति कृत्वा तत् इष्टस्य अन्वाख्यानं प्रतिपादनं च कृतं भवति। अतः शब्दोपदेशः कर्तव्यः, न तु अपशब्दोपदेशः। उभयोपदेशस्तु नैव कर्तव्यः। शब्दोपदेशः अपशब्दोपदेशः इत्यत्रैव अपशब्दोपदेशः बहुकालं स्वीकरोति, गरीयान् अस्ति। यदि उभयोपदेशः क्रियते तद् इतोपि गरीयद् भवति। शब्दाः अपि वक्तव्याः, अपभ्रंशाः अपि वक्तव्याः इत्युक्ते इतोपि दीर्घकालं स्वीकरोति। तस्मात् अन्यतर उपदेशः कर्तव्यः। एकस्मिन् उपदिष्टे अपरं ज्ञातं भवति। वैयाकरणानाम् अयं स्वभावः। इदानीं दशभ्यः कार्यं वक्तव्यमस्ति चेत् तत्र यत्र लघुरूपेण वक्तव्यमस्ति तद् वदन्ति, इतरेषां कृते शेषशब्देन व्यपदेशं कुर्वन्ति। यथा यूस्त्र्याख्यो नदी, नेयङ्वं स्थानावस्त्री इत्यादि सूत्रैः नदी संज्ञा विधीयते। नदी संज्ञा विधानं सुलभं भवति। ततः परं किं क्रियते? शेषोऽभ्यसति इति सूत्रं क्रियते। यत्किमपि अवशिष्टं तत्सर्वं घिसंज्ञां प्राप्नोति इत्युच्यते। अतः उपात्तादन्यः शेषो भवति। एवमेव अत्रापि शब्दोपदेशः क्रियते चेत् तद्भिन्नः अपशब्दोपदेशो भवति, अपशब्दोपदेशः क्रियते चेत् तद्भिन्नः शब्दः भवति। इत्येवं रूपेण परिशेषन्यायेन अत्र इष्टसिद्धिर्भवति। तस्मात् उभयोपदेशस्तु न कर्तव्यः इति शब्दोपदेशः कर्तव्यः इत्येतत् सिद्धं जातम्। तत्र इदानीं शब्दोपदेशः क्रियते इति सिद्धे अस्तु शब्दोपदेशः कृतः, शब्दाश्च ज्ञाताश्चेत् ज्ञानेन ते धर्मम् उत्पादयन्ति वा अथवा प्रयोगेन धर्मम् उत्पादयन्ति वा? किं शब्दस्य ज्ञाने धर्मः उत्पद्यते उत प्रयोगे इति इदानीं प्रश्नः। अस्य प्रश्नस्य उत्पत्तौ किञ्चित् बीजमस्ति। ये शब्दान् जानन्ति ते सर्वे सम्यक् प्रयोगं कुर्वन्ति इति कोऽपि नियमः नास्ति। अथवा यः शब्दान् सम्यक् जानाति अर्थात् शास्त्रम् अधीत्य प्रवृत्तो भवति सः सर्वः किं सम्यक् ज्ञानवान् एव अस्ति इत्यपि वक्तुं न शक्यते इति संशयश्च कदाचित् भवितुम् अर्हति। कदाचित् अज्ञात्वापि साधुप्रयोगाः कृताः भवन्ति। अतः इदानीं किं ज्ञाने धर्मः इति वदामः उत प्रयोगेन धर्मः इति वदामः इति प्रश्नः। तत्र ज्ञाने धर्मः इति पक्षेपि क्लेशः अस्ति, प्रयोगे धर्मः इति पक्षेपि कश्चन क्लेशो अस्ति।
तर्हि उभयपक्षेऽपि दोषग्रस्तत्वात् यदि एकतरः पक्षः अदुष्टः दोषरहितः स्यात् तर्हि तं पक्षं स्वीकृत्य स्थाप्यते स्म। परन्तु उभयोः पक्षयोर्मध्ये कश्चित् क्लेशः अस्ति, तस्मात् चर्चया समाधानं करणीयमापतति इति कृत्वा इह चर्चा विषयत्वेन सः आदृतः भाष्यकारैः। किं शब्दस्य ज्ञाने धर्मः उत प्रयोगे इति। तत्र एकः भाष्यप्रयोगः एकः पूर्वपरयोः इति सूत्रस्थः वर्तते। एकः शब्दः सम्यक् ज्ञातः शास्त्रान्वितः सम्यक् किं सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति इति। एतस्य अन्यथापि प्रयोगः अस्ति। एकः शब्दः सम्यक् ज्ञातः सुष्ठुः प्रयुक्तः स्वर्गे लोके कामधुक् भवति इति। तत्र उभयं श्रूयते। सम्यक् ज्ञातः सम्यक् प्रयुक्तः सुष्ठुः प्रयुक्तः इति। तर्हि स्वर्गे लोके कामधुक् भवति इति कथनेन किम् अत्र ज्ञानं धर्मोत्पादकम् उत प्रयोगः धर्मोत्पादकः इति तस्य प्रश्नः उत्पन्नः। तस्य समाधानार्थं प्रयत्नः क्रियते। तत्र कश्च अत्र विशेषः इति प्रश्नः। अतु ज्ञाने वा धर्मो भवतु उत प्रयोगेन वा कः अत्र विशेषः, कः अत्र विशेषः इति प्रष्टुः कः भेदः इति प्रश्नः। ज्ञानेन वा धर्मो भवतु अथवा प्रयोगेन वा धर्मो भवतु कः अत्र विशेषः। किमर्थम् अयं प्रश्नः कुतः उत्पन्नः, अस्य प्रश्नस्य उत्पत्तौ बीजं किम् इति प्रश्ने तत्र सम्यक् ज्ञातत्वमस्ति चेदेव साधुप्रयोगः कर्तुं शक्यते। अथवा साधुप्रयोगः कृतश्चेत् एतत् ज्ञातुं शक्यते अयं सम्यक् जानाति इति। अतः अत्र सुप्रयुक्तत्वं सुज्ञानपूर्वकं सुज्ञानमस्ति चेदेव सुप्रयोगो भवितुमर्हति इत्येवं रूपेण अस्ति साङ्कर्यमिति कृत्वा प्रश्नः पृच्छ्यते कश्च अत्र विशेषः इति पृष्टे प्रथमः पक्षः अस्ति ज्ञाने धर्मः उत प्रयोगे इत्यत्र ज्ञाने इति पक्षः। अस्तु ज्ञाने धर्मः इति स्वीकुर्मः इति चेत् विचारणा आरभ्यते। ज्ञाने धर्मः इति चेत् तथा अधर्मः। यदि ज्ञानेन मात्रेण धर्मोत्पत्तिर्भवति इत्युच्यते तर्हि अधर्मस्याप्युत्पत्तिर्भवति। अयि भो कथं ज्ञानेन धर्मः खलु उत्पन्नः स्यात् अधर्मः कथम् उत्पद्यते इति पृष्टे यथा अनेन साधुशब्दाः ज्ञायन्ते तद्वद् असाधुशब्दाः अपि अनेन ज्ञायन्ते एव। इतः प्रागेव उक्तं शब्दोपदेशः क्रियते चेत् तेन अवगम्यते इतः अन्ये सर्वे अपशब्दाः इति। तर्हि शब्दाः ज्ञायन्ते इत्युक्ते अपशब्दाः अपि तेन ज्ञायन्ते एव। तर्हि यथैव हि शब्दज्ञाने धर्मो भवति एवम् अपशब्दज्ञाने अधर्मोऽपि भवति। तस्मात् ज्ञाने धर्मः इति स्वीक्रियमाणे यथा धर्मोत्पत्तिः तद्वद् अधर्मस्याप्युत्पत्तिर्भवति इति क्लेशः खलु इति एकः प्रश्नः। द्वितीयः कः प्रश्नः, अथवा अधिकः अधर्मः एव प्राप्नोति, धर्मः अधर्मः एव अधिकः प्राप्नोति। कथमधिकः अधर्मः, इदानीमेव उक्तम् एकस्य शब्दस्य बहवः अपभ्रंशाः इति। तर्हि बहु अपभ्रंशज्ञानेन एकशब्देन धर्मः ज्ञातः। तर्हि एकः शब्दः धर्मं जनयति, बहवः शब्दाः अधर्मं जनयन्ति चेत् कस्य आधिक्यं जातम्, अधर्मस्यैव आधिक्यं जातम्। अथवा भूयान् धर्मः प्राप्नोति, धर्मः अल्पः प्राप्नोति, अधर्म एव अधिकः प्राप्नोति। कथं, भूयांसः अपशब्दाः अल्पीयांसः शब्दाः, अतः अत्र अधर्म एव अधिकः प्राप्तः स्यात् इत्यपि एकः क्लेशः। अतः अपभ्रंशः अपशब्दः स्यात्, अपभ्रंशज्ञानेन धर्मापेक्षया अधर्म एव अधिकः उत्पन्नः स्यात्। यथा उक्तं मया गौः इति एकस्य शब्दस्य गावी गोणी गोता गोपोतलिका इत्यादयः बहवः अपभ्रंशाः भवन्ति। तर्हि बहु अपभ्रंशसत्वात् अधिक अधर्मोत्पत्तिप्रसङ्गः इति प्रश्नः। तर्हि अस्तु ज्ञाने धर्मः इति पक्षः मास्तु। ज्ञाने धर्मः इति अयं पक्षः दोषग्रस्तः। तस्मात् किं करिष्यामि,
प्रयोगे धर्मः इति पक्षं स्वीकरिष्यामि इति द्वितीयपक्षे चर्चा आरभ्यते। ज्ञाने धर्मः इति पक्षं पार्श्वे संस्थाप्य अस्तु प्रयोगे आचारे नियमः, प्रयोगे धर्मः इति वदति। किञ्च प्रयोगे धर्मः इति वक्तुम् इतोप्येकं विनिगमकमस्ति। किं तद् विनिगमकम्? ऋषिवाक्यमत्र एकं वर्तते। ते सुराः हेलयो हेलय इति कुर्वन्तः परा बभूवुः इति वाक्यम्। हेलयो हेलयः इति कुर्वन्तः, कुर्वन्तः इत्युक्ते प्रयुञ्जानाः इत्यर्थः। तत्र हे अरयः इति वक्तव्यमासीत्, रेफः वक्तव्यः। रेफे वक्तव्ये तैः हे लयः इति प्रयोगः कृतः। तर्हि अलयः अलयः इति रेफस्य स्थाने लकारस्य प्रयोगेण असुराः अधर्मं प्राप्तवन्तः। तस्य अधर्मस्य प्रभावेण तैः देवानां सकाशे युद्धकाले पराजयः प्राप्तः इति वेदवाक्यं वदति। तर्हि अनेन वेदवाक्येन कः पक्षः सिद्धः भवति? प्रयोगे धर्मः, अर्थात् प्रयोगः धर्माधर्मजनकः इत्यर्थः सिद्धो भवति, न तु ज्ञानम्। अत्र किं वदति वेदः? अलयः अलयः इति दुष्टप्रयोगेन अधर्मः उत्पन्नः इति प्रतिपादयति। अतः अधर्मोत्पत्ति हेतुतां वेदः प्रयोगत्वेन उपपादयति इति कृत्वा न केवलं ज्ञानं धर्मस्य अधर्मस्य वा जनकं भवितुमर्हति। तस्मात् ज्ञाने धर्मः इति न वक्तव्यं, किन्तु प्रयोगे धर्मः इत्येव वक्तव्यम् इत्यपि वर्तते। अतः नापभाषितवै न अपभाषितवै इत्यस्ति, न तु न ज्ञातव्यमिति। अतः ज्ञानं न भवेदिति, असाधुशब्दस्य ज्ञानं न भवेदिति निषेधः कुत्रापि न कृतः। असाधुशब्दाः न प्रयोक्तव्याः इत्येव उक्तम्। तस्मात् ज्ञाने धर्मः इति पक्षः न स्वीकरणीयः, अयं वेदविरुद्धः। अतः प्रयोगे धर्मः इत्येव पक्षः स्वीकर्तव्यः इति पूर्वपक्षः। सत्यं खलु? तर्हि ज्ञाने धर्मः उत प्रयोगे इति पृष्टे कश्चात्र विशेषः इति पृष्टं भाष्यकारेण। तत्र पूर्वपक्षी वदति ज्ञाने धर्मः इति पक्षः यदि स्वीक्रियते तर्हि एतावन्तः क्लेशाः भवन्ति, अधर्मः अधिकः उत्पद्यते, वेदवाक्यविरोधश्च सञ्जायते इति। अस्तु, तर्हि प्रयोगे धर्मः इति पक्षमेव स्वीकरिष्यामि इति यदि भाष्यकारः वदति तर्हि प्रयोगे धर्म इति चेत् पुनरेकः क्लेशः सम्पद्यते इति पुनः पूर्वपक्षी तत्र उपस्थितो भवति। अस्तु, तर्हि प्रयोगे धर्मः इति चेत् यदि प्रयोगे धर्मः सर्वो लोकः अभ्युदयेन युज्येत इति एकः क्लेशः। सर्वो लोकः इत्युक्ते यः कश्चित् जनः इत्याशयः। सर्वः लोकः इत्युक्ते यः सर्वः प्रयोगं करोति सः सर्वः इत्यस्मिन् अर्थे सर्वलोकशब्दः। लोके भवः लौकिकः इह लोकशब्देन विवक्षितः। अतः सर्वः लोकः अभ्युदयेन युज्येत। अभ्युदयः इत्युक्ते धर्मोत्पत्त्याः उत्कर्षप्राप्तिः, अभ्युदयेन युज्येत। यदि प्रयोगे धर्मः तर्हि सर्वो लोकः अभ्युदयेन युज्येत इति पूर्वपक्षी पृच्छति। तदा भाष्यकारः एकं काकुप्रश्नं करोति। काकुप्रश्नः इत्युक्ते यस्य प्रश्नस्य दार्ढ्यं न भवति सः प्रश्नः काकुप्रश्नः। कः सः? कश्चेदानीं भवतः मत्सरः यदि सर्वो लोकः अभ्युदयेन युज्येत। भवतु सर्वस्य लोकस्य अभ्युदयः, किमर्थं भवता सर्वलोको अभ्युदयः मास्तु इत्युच्यते इति पृष्टे सः पूर्वपक्षी वदति न खलु कश्चिन् मत्सरः प्रयत्नानर्थक्यं तु भवति, फलवता नाम यत्नेन भवितव्यम् इति। प्रयत्नस्य अनर्थक्यं भवति। कश्चित् व्याकरणम् अधीत्य साधुशब्दं ज्ञात्वा प्रयोगं करोति, कश्चित् तु व्याकरणाद्यध्ययनम् अकृत्वैव प्रयोगं करोति। तर्हि कश्चित् अध्ययनं कृत्वा प्रयोगं करोति, कश्चित् अनधीत्यैव प्रयोगं करोति। तर्हि उभयोरपि किं जायते? धर्मोत्पत्तिर्जायते एव।
यतो हि प्रयोगे धर्मः इत्युक्तम्। अतः इदानीं किं जातं, यदि ज्ञात्वा प्रयुज्यते, व्याकरणाध्ययनं कृत्वा शब्दाः प्रयुज्यन्ते तर्ह्यपि धर्मः उत्पद्यते, यदि व्याकरणाध्ययनं न क्रियते तर्ह्यपि धर्मः उत्पद्यते शब्दप्रयोगेन चेत् किमर्थं व्याकरणम् अध्येतव्यम् इत्येकः प्रश्नः पुनरागच्छति। अतः इदानीं यत्नस्य फलवता नाम यत्नेन भवितव्यं, न च यत्नः फलाद् व्यतिरेक्यः। अतः अयमिदानीं व्याकरणाध्ययनरूपः यः यत्नः सः व्यर्थः भवति यदि प्रयोगमात्रेण धर्मः उत्पद्येत। अतः यदि प्रयोगे धर्मः इति वदति तर्हि व्याकरणाध्ययनं केनापि न कृतं स्यात् इत्येव दोषः। तस्मात् ज्ञाने धर्मः इति पक्षः अस्ति चेदपि क्लेशः, अथवा प्रयोगे धर्मः इत्यस्ति चेदपि क्लेशः। एतावदेव न, प्रयोगे धर्मः इति पक्षे इतोप्येकः क्लेशः अस्ति, व्याकरणमधीत्यापि केचन प्रयोगं सम्यक् न कुर्वन्ति, केचन व्याकरणम् अनधीत्यापि सम्यक् प्रयोगं कुर्वन्ति। तर्हि व्यतिरेकः जातः। अध्ययनं कृत्वापि साधुप्रयोगः न क्रियते इति कृत्वा धर्मः नोत्पद्यते, अनधीत्यापि साधुप्रयोगः क्रियते इति कृत्वा धर्मः उत्पद्यते। तस्मात् अध्ययनमिदानीं धर्मोत्पादकम् इति एकः पक्षः एव नष्टः जातः। तर्हि अध्ययनं किमर्थं कर्तव्यम्, अध्ययनं मास्तु इति सिद्धं जायते। यदि प्रयोगे धर्मः इति वदामः तर्हि व्याकरणमध्येतुं कोऽपि प्रवृत्त एव न स्यात् इत्येव इदानीं क्लेशः। अतः भाष्यकार एव स्वयं लिखति, ननु च ये कृतप्रयत्नास्ते साधीयशब्दान् प्रयोक्ष्यन्ते अत एव साधीयया अभ्युदयेन योक्ष्यन्ते। अतः ये सम्यक् पठित्वा गच्छन्ति ते सम्यक् साधुशब्दान् प्रयोगं कुर्वन्ति, अतः साधुशब्दप्रयोगेन अधिकतरत्वेन धर्मः उत्पद्यते इति चेत् तथा नास्ति। लोके व्यतिरेकोऽपि वै लक्ष्यते। दृश्यन्ते हि कृतप्रयत्नाश्च अप्रवीणाः, सम्यक् व्याकरणमधीत्यापि वाक्यादिकं सम्यक् रचयितुं न शक्नुवन्ति। अकृतप्रयत्नाश्च प्रवीणाः, व्याकरणं नाधीतम् अथापि सम्यक् भाषन्ते। तत्र इदानीं फलव्यतिरेकोऽपि स्यात्। अतः अध्ययनं धर्मोत्पादकम् इति वक्तुमेव न शक्तं स्यात्, येन व्याकरणाध्ययनात् सर्वः विमुखः स्यात् इति क्लेशः। इति एवं ज्ञाने धर्मः इति पक्षेऽपि दोषः, अथवा प्रयोगे धर्मः इति पक्षेऽपि दोषः इति उभयपक्षेऽपि दोषः तथैव आगत्य पतितः। उभयतः पाशा रज्जुः इति वज्जातम्। अत्र इदानीं नियमः क्रियते, किं ज्ञाने धर्मः इति वक्तव्यम् उत प्रयोगे इति इदानीं पुनः उत्तरं दीयते भाष्यकारे। पृच्छन्तु, प्रश्नः अस्ति चेत् पृच्छन्तु। पाठनं कुत्र भवति महोदय पुस्तके? ते सुरा हेलयोः हेलयः इति कुर्वन्तः पराभूतेन तत्र नास्ति। इदं प्रयोजनाधिकरणं समाप्य ज्ञाने धर्मः उत प्रयोगे इति एकम् अधिकरणमस्ति उपान्त्ये। भवतां निकटे कीदृशं पुस्तकमस्ति इति अहं न जानामि। प्रदीपप्रद्योतपुस्तकमेव सहितं वा? प्रदीपोद्योतसहितम् इत्युक्ते एकक्षणमहं वक्ष्यामि पुस्तके कुत्र अस्ति इति। पुस्तके मम पुस्तके 270 पृष्ठसंख्या। 270? पुनः शब्दस्य ज्ञाने धर्मः उभोस्वित् प्रयोगे प्रदीपः पुनरिति इति अनन्तरं ज्ञाने धर्म इति चेत् तथा धर्मः इति ते पक्षाः इदानीं तथा अधर्मः आचारे नियमः। भवान् इदानीं कुत्र? अहमिदानीम् अस्तु तर्हि ज्ञाने धर्मः इत्यत्र स्थितः। ज्ञाने धर्मः इति चेत् तथा अधर्मः न ततोप्यग्रे, ततः पृष्ठद्वयमग्रे अस्तु तर्हि ज्ञाने धर्मः इति उत्तरभाष्यम्। इदानीं चर्चा समाप्ता। चर्चां समाप्य उत्तरभाष्यम् आगतः।
अत्र किञ्चित् नेट्वर्क् समस्या आसीत् महोदय। एवं तर्हि नापि ज्ञाने धर्मः नापि प्रयोगे एव किं तर्हि शास्त्रपूर्वके प्रयोगे अभ्युदयः इत्यत्र अहमिदानीम् आगतः। किं तर्हि प्रयोगे अस्तु तर्हि प्रयोगे इत्यस्याप्यग्रे 73 पेज् मध्ये अन्ते प्रयोगे सर्वलोकस्य तत्सर्वं सम्पन्नं शास्त्रपूर्वके प्रयोगे अभ्युदयस्तत्तुल्यं वेदशब्देन इति अस्ति खलु आर्टिकल् वेदशब्देन तत्र अत्र अच्छा अस्तु अस्तु तर्हि इदानीं किं कुत्र स्थितं न धर्मे ज्ञाने धर्मः वा प्रयोगे इति पृष्टे नापि ज्ञाने धर्मः नापि प्रयोगे धर्मः तर्हि कथं धर्मः इति पृष्टे शास्त्रज्ञानपूर्वकप्रयोगे धर्मः। एवं किं कथमुच्यते ज्ञाने धर्मः उत प्रयोगे इति पृष्टं ज्ञाने वा धर्मः इति वक्तव्यम् अथवा प्रयोगे वा धर्मः इति वक्तव्यम्। तत्यक्त्वा किं वदति भवान् शास्त्रज्ञानपूर्वकप्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन इति वदति। तर्हि अत्र कारणं किं शास्त्रज्ञानपूर्वकप्रयोगः कर्तव्यः इत्यत्र किं निमित्तम् इति प्रश्ने वेदशब्दाः निमित्तम्। वेदशब्दाः इत्युक्ते वैदिकाः शब्दाः वैदिकाः प्रयोगाः अत्र कारणं भवन्ति। तत्तुल्यं वेदशब्देन शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन। यतोहि वेदशब्दाः अपि एवम् अभिप्रयन्ति तत्र प्रयोगाः सन्ति। योग्निष्टोमेन यजेत य उचैनमेवं वेद इति प्रयोगः। योग्निन्नाचिकेतं चिनुते य उचैनमेवं वेद तत्र पदानि सन्ति य उचैनमेवं वेद इति। अतः वेदशब्दानाम् अर्थज्ञानपूर्वकं यः अनुतिष्ठति सः अभ्युदयेन युज्यते इति ज्ञानपूर्वकप्रयोगः वेदवाक्येऽपि निहितः अस्ति। अतः तद् वेदवाक्यप्रामाण्येन इहापि शास्त्रे यः शास्त्रज्ञानपूर्वकं शब्दप्रयोगं करोति अर्थात् शास्त्रमधीत्य शब्दान् यः प्रयुङ्क्ते सः अभ्युदयेन युज्यते तस्य धर्मप्राप्तिर्भवति अन्यथा धर्मप्राप्तिर्न भवति इति भाष्यकारः व्यवस्थापयति। न वा एव एतेन किं सिद्धं ज्ञाने धर्मः इति चेत् अधर्मः इति आसीत् परन्तु इदानीं तथा नास्ति। ज्ञानपूर्वकं प्रयोगः कृतश्चेदेव धर्मः। अतः केवलम् अपशब्दाः ज्ञायन्ते इति कृत्वा अधर्मः नोत्पद्यते यतोहि अपशब्दस्य प्रयोगः न कृतः। केवलं तेन प्रयोगः क्रियते इति कृत्वा सर्वः लोकः अभ्युदयेनापि न युज्यते। किमर्थं तस्य ज्ञानं नास्ति शास्त्रज्ञानं नास्ति। अतः यः शास्त्रज्ञानवान् साधुप्रयोगं च करोति सः धर्मं प्राप्नोति। तर्हि यस्तावत् साधुप्रयोगं करोति शास्त्रज्ञानपूर्वकं तस्य धर्मः उत्पद्येत यस्तावत् शास्त्रज्ञानपूर्वकं प्रयोगं कर्तुं न शक्नोति साधु तस्य तु धर्मः इदानीं नोत्पद्येत इत्यपि क्लेशः तदवस्थः भवति। यतोहि सिद्धान्तितः पक्षः कः वेदशब्दाः नियमपूर्वमधीताः फलवन्तो भवन्ति एवं यः शास्त्रपूर्वकं शब्दान् प्रयुङ्क्ते सः अभ्युदयेन युज्यते इति सिद्धम्। अतः नियमपूर्वकं शास्त्रज्ञानपूर्वकम् अधीत्य प्रवृत्ताः फलवन्तो भवन्ति। अतः कथं कर्तव्यं केन रूपेण कर्तव्यम् अस्य वेदवाक्यस्य कः अर्थः कस्मिन् अर्थे अस्य प्रवृत्तिः इति अज्ञात्वा यः यागादिषु उपस्थितो भवति सः अतिशयेन अभ्युदयेन नैव प्राप्यते इति नाशयः। धर्मस्तु कृतत्वादल्पः प्राप्यते अतिशयतः यावान् प्राप्तव्यः तावत्तु न प्राप्यते अतिशयेन अभ्युदयेन न युज्येत। तस्मात् अतिशयाभ्युदयः यदि प्राप्तव्यः तर्हि तदेकमेव भवितुमर्हति ज्ञानपूर्वकप्रयोगः। अतः शास्त्रज्ञानं प्राप्तव्यं शास्त्रज्ञानपूर्वकं प्रयोगः कर्तव्यः तर्ह्येव धर्मः उत्पद्यते।
अतः केवलमहं संस्कृतभाषां जानामि इति एतावन्मात्रेण धर्मः न उत्पद्यते इति भाष्यकारस्य अभिप्रायः। तस्मात् शास्त्रज्ञानपूर्वकम् इत्यनेन व्याकरणशास्त्रं किमर्थं वर्तते? प्रक्रियानिर्वाहार्थं वर्तते। अतः प्रक्रिया ज्ञानपूर्वकं यः शब्दान् प्रयुङ्क्ते सः अतिशयेन अभ्युदयेन युज्यते, यथा वेदशब्दाः तत्र प्रमाणम् इति। शास्त्रज्ञानपूर्वक प्रयोगे अभ्युदयस्तत्तुल्यं वेदशब्देन इति भाष्यकारः सिद्धान्तमेकम् उपस्थापयति। एतावतापि भाष्यकारस्य सन्तुष्टिर्न जायते। केवलं शब्दज्ञानेन धर्मः इत्यपि वक्तुमिच्छति भाष्यकारः। न केवलं ज्ञानपूर्वकप्रयोगेन किन्तु ज्ञानेनापि धर्मो भवति इति वक्तुमिच्छति। अथवा पुनरस्तु ज्ञाने इति। भोः यदि ज्ञाने धर्मः इति उच्यते तर्हि मया पूर्वमेव पृष्टं ज्ञाने धर्मः इति चेत् तथा अधर्मः इति। एकैकस्य शब्दस्य बहवः अपभ्रंशाः भवन्ति, तस्मात् ज्ञाने धर्मः इति यदि भवता पक्षः तर्हि अधर्मः एव तावदपेक्षया अधिकः खलु प्राप्नोति इत्युक्तं मया। तस्मात् भवान् कथं ज्ञाने धर्मः इति पक्षं वक्तुं शक्नोति इति पृष्टे तदा भाष्यकारः वदति नास्त्येवं भवदुक्तं समीचीनम्। कुतः सम्यक् नास्ति भवदुक्तम् इत्युक्ते शब्दप्रमाणकाः वयं, शब्दः इत्युक्ते वेदः इत्यर्थः। वेदप्रमाणकाः वयं, यच्छब्दाः तदस्माकं प्रमाणम्। किमाह शब्दः? शब्दश्च शब्दज्ञाने धर्ममाह। कुत्र? एकः शब्दः सम्यक् ज्ञातः सुष्ठुप्रयुक्तः स्वर्गे लोके कामदुग्भवति इति वाक्ये एकः शब्दः सम्यक् ज्ञातः धर्ममुत्पादयति इत्युक्तम्। एकः अपशब्दः ज्ञातः अधर्ममुत्पादयति इति वेदवाक्यं न वदति। तर्हि वेदवाक्यं किं वक्ति? शब्दज्ञानेन धर्मः उत्पद्यते इति वक्ति, न तु अपशब्दज्ञानेन अधर्मः उत्पद्यते इति। अतः शब्दप्रमाणकाः वयं, यच्छब्दाः तदस्माकं प्रमाणं। शब्दश्च शब्दज्ञाने धर्ममाह, न तु अपशब्दज्ञाने अधर्मम्। अतः अपशब्दज्ञानमस्ति इति कृत्वा अधर्मः प्राप्यते इति तु नास्ति। अतः यथा लोकेपि एवम् उपविष्टः यागेपि, तत्र याज्ञिके कर्मणि श्रौतेष्ट्यादिषु किमुच्यते? किम् असत्यं न भाषितव्यम् इत्यादिकं। तत्र सत्यवाक् भवतु भवान्, सत्यवाक्त्वं तत्र विधीयते। तर्हि तत्र प्रतिषिद्धमस्ति असत्यवाक्त्वं। तर्हि असत्यं यदि प्रयुज्यते सः तदानीम् अधर्मेण युक्तो भवति, अधर्मः तत्र उत्पद्यते। यतो हि तत्र प्रतिषेधः कृतः असत्यकथनस्य। तर्हि सत्यमेव वक्तव्यम्, असत्यं न वक्तव्यम् इति तत्र प्रतिषेधः कृतः। अतः असत्यकथनं तत्र अधर्माय भवति, अथवा अपभ्रंशः तत्र अधर्माय भवति वैदिके। लौकिके प्रयोगे तु अपभ्रंशज्ञानं न अधर्माय भवति। अतः यच्च पुनः अशिष्टाप्रतिषिद्धं नैव तद्दोषाय भवति नाभ्युदयाय। तद्दोषमपि न कल्पयति, अभ्युदयमपि न सम्पादयति। यथा हिक्कितहसितकण्डूयितानि नैव दोषाय भवन्ति न अभ्युदयाय। एवं याज्ञे कर्मणि उपविष्टः मध्ये पिपासाधिक्यात् इति हिक्कनम् आगतं चेत् हिक्कनं किम् अधर्मम् उत्पादयति वा इति पृष्टे नास्ति। न वा तत् प्रतिषिद्धं न वा विहितम्। अतः तस्मात् अधर्मः न उत्पद्यते। तस्मात् यत् शब्दाः वेदः यमर्थं प्रतिपादयति तदस्माकं प्रमाणम्। वेदश्च शब्दज्ञाने धर्ममाह, न तु अपशब्दज्ञाने अधर्मम्। तस्मात् ज्ञाने धर्मः इत्ययमपि पक्षः साधुरेव भवति इति भाष्यकारः ज्ञाने धर्मः इत्येतमपि पक्षं संस्थापयति। ज्ञाने धर्मः इति पक्षे प्रथमम् इदानीम् उत्तरं किमुक्तम्? अपशब्दज्ञानेन अधर्मः नोत्पद्यते इत्युक्तम्।
तत्र एतदपि उपोद्बलकं भवति इमे अपभ्रंशाः इति यदि अस्माकं ज्ञानम् उत्पद्यते तर्हि एते कदापि न प्रयोक्तव्याः साधुशब्दाः एते एव इमे अपशब्दाः। इदानीं पश्यन्तु, गृहे 10 जनाः आगताः, तत्र इदानीं नवजनानां नामज्ञानं मम अस्ति। 10 जनानां पट्टिका मम हस्ते अस्ति, 10 जनाः अत्र उपविष्टाः, तदानीं नवानां मम मुखपरिचयेन नामज्ञानम् अस्ति चेत् अहं किं करोमि? अयं दशमः एतन्नामकः स्यात् इति अनुमिनोमि। तर्हि एतस्य अनुमानज्ञानापेक्षया सम्यक् एतस्य दशमस्यापि इदं नाम इति यस्य स्पष्टज्ञानमस्ति मम, तर्हि इतोपि अभ्युदयः खलु मम। तद्वदत्रापि इमे अवश्यम् अपशब्दाः एते न प्रयोक्तव्याः, इमे एव शब्दाः इमे प्रयोक्तव्याः इति साधुशब्दज्ञानम् असाधुशब्दज्ञानम् उभयमस्ति चेत् अतिशयितः अभ्युदयः भवति। अतः अपशब्दज्ञानपूर्वकं यः शब्दज्ञानं प्राप्नोति सः इतोपि अधिकं धर्मं प्राप्नोति। तस्मात् अपशब्दज्ञानम् अधर्मस्य उत्पादकम् इति यत् पूर्वपक्षिणा उक्तं तत् सम्यक् न इत्युक्तम्। अथवा पूर्वपक्षिणा यदुक्तं तत् सम्यक् इति स्वीकुर्मः। शब्दज्ञानेन धर्मः अपशब्दज्ञानेन अधर्मः इति भवति इति स्वीकुर्मः। तर्ह्यपि क्लेशो नास्ति, ज्ञानेन धर्मः उत्पन्नो भवति, अधर्मः अधिकः न भवति। कथम् अधर्मः अधिकः न भवति इति पृष्टे एकम् उदाहरणं दर्शयति भाष्यकृत्। कूपखानकवद् एतद् भविष्यति। यदा कूपखननत्र किं क्रियते? मासं यावत् कूपखननं क्रियते। तद् जलम् अधिकम् अधः अस्ति चेत् 50 फीट् परिमितम् अधः अस्ति चेत् तावत् खननार्थम् उपमासः कालः तस्य अपेक्षितः। तर्हि मासं यावत् खननकाले कियत् धूलिरुत्पद्यते? तत्सर्वं धूलिः अस्य शरीरे एवं मिश्रितं भवति, शरीरलग्नं संलग्नं भवति, पांसुभिश्च आकीर्णः भवति अयम्। परन्तु यदा तत्रैव जलम् उत्पद्यते, 50 दिनताडनादूर्ध्वम् एकस्मिन् दिने जलम् उत्पद्यते, तत्र इदानीम् एकस्मिन् दिने उपलब्धेन जलेन 50 दिनस्यापि सर्वां धूलिमयम् अपाकरोति एकस्मिन् दिने उत्पन्नेन जलेन। तस्मात् एवमेव एतद्भवति। अपशब्दज्ञानेन एतावान् अधर्मराशिः उत्पन्नः भवतु, सः एकेन शब्दज्ञानेन नष्टो भवति। तस्मात् अत्र अधर्माधिक्यं न भवति, धर्माधिक्यमेव। अथवा कूपखानकवद् एतद् भविष्यति। तद्यथा कूपखानकः कूपं खनन् यद्यपि मृदा पांसुभिश्च आकीर्णो भवति, परन्तु सः अप्सु सञ्जातासु तत एव यद् कूपं तेन खनितं तत्र सम्पन्नेन जलेन तत एव तं गुणमासादयति। गुणमासादयति इत्युक्ते अप्सुभिः अप्सुभिः किं करोति? पांसु अपनोदनं करोति, गुणमासादयति, येन च दोषः निर्हण्यते, भूयसा च अभ्युदयेन उच्यते। एवम् इहापि यद्यपि अपशब्दज्ञानेन अधर्मः उत्पद्यते, तदापि तत्र उत्पन्नेन अग्रिमेण धर्मेण सः अधर्मः सर्वः नष्टो भवति। तस्मात् शब्दज्ञाने धर्मः अपशब्दज्ञाने अधर्मः इत्येतत् स्वीकृत्यापि ज्ञाने धर्मः इति अयं पक्षः साधयितुं शक्यः इत्युत्तरं दत्तम्। इतोप्येकः प्रश्नः तेन पृष्टः आसीत्। वेदशब्दाः प्रयोगे धर्माधर्मविचारं कुर्वन्ति, हेलयो हेलय इति कुर्वन्तः परा बभूवुः इत्यत्र, परन्तु भवता ज्ञाने धर्मः इत्युच्यते चेत् प्रयोगे धर्मः इति यद् वेदवाक्यं वदति तेन सह विरोधः सञ्जायते इति। परन्तु तत् कुत्र अपशब्दप्रयोगे अधर्मः इति कुत्र? याज्ञिके कर्मणि तत्, न तु लौकिके प्रयोगे। तत्र एकं दृष्टान्तं दर्शयति। द्वौ मुनयः आस्तान्, द्वौ मुनी आस्तान्, ऋषयः। तौ यर्वाणः तर्वाणः इति प्रयोगं कुर्वन्तौ आस्तान्।
यद्वा नः तद्वा नः इति वक्तव्यमस्ति। परन्तु किं प्रयुज्यते तैः? यर्वाणः तर्वाणः इति प्रयोगः क्रियते। परन्तु यागः यदा अनुष्ठेतव्यः तदानीं तु यद्वानः तद्वानः इत्येव उच्यते। तर्हि लोकप्रयोगसन्दर्भे लौकिके प्रयोगे तर्हि तैः दुष्टप्रयोगः क्रियमाणः, यद्वानः इति वक्तव्यमासीत्, परन्तु यर्वाणः इति प्रयुज्यते। अथापि ते दोषं न प्राप्नुवन्ति इति एकम् एतत् दर्शयति। तत्र यर्वाणस्तर्वाणो नाम ऋषयो बभूव। ऋषयः इत्युक्ते न केवलं मादृशाः काश्चन व्यक्तयः, किन्तु ऋषित्वतुल्यत्वम् अर्थात् मन्त्रद्रष्टृत्वं सम्पत्तव्यं चेत् तत्र धर्मः तावान् भवेत्। प्रत्यक्ष तत्र विशेषणं वदति, प्रत्यक्षधर्माणः परापरज्ञाः विदितवेदितव्याः अधिगतयाथातथ्याः तादृशाः ते ऋषयः। प्रत्यक्षधर्माणः इत्युक्ते सर्वविषयक प्रत्यक्षज्ञानमस्ति, अनुमानं नैव कर्तव्यमस्ति। परापरज्ञाः एतत् परम् इदम् अपरम् अर्थात् परम् इदं लोकः कः अर्थात् ज्ञातव्यं किं, गन्तव्यं प्राप्तव्यः कः इत्येतद् विषये स्पष्टकल्पनावन्तः। विदितवेदितव्याः, ब्रह्म ज्ञातमस्ति, विदितं ब्रह्म तद् वेदितव्याः अधिगतयाथातथ्याः ते ऋषयः। परन्तु तैः लोके किं क्रियते? यर्वाणः तर्वाणः इति प्रयुज्यते। तर्हि अधर्मः कुतः नोत्पन्नः इत्युक्ते याज्ञिके कर्मणि सः नियमः, लौकिके दुष्टप्रयोगे अयं क्लेशः नास्ति। तस्मात् ज्ञाने धर्मः इति अयं पक्षः सुलभतया साधयितुं शक्यः। अतः ज्ञाने धर्मः अथवा शास्त्रपूर्वकप्रयोगे धर्मः इति पक्षद्वयं भाष्यकारेण ज्ञापितम्। तर्हि ज्ञाने धर्मः इत्युक्ते ज्ञानमित्युक्ते शब्दस्वरूपज्ञानं न, शब्दप्रक्रिया शास्त्रज्ञानं। तज्ज्ञानेन धर्मः उत्पद्यते। अथवा शास्त्रपूर्वकं यः प्रयोगं करोति तेन वा धर्मः उत्पद्यते, न केवलं प्रयोगमात्रेण धर्मः उत्पद्यते इत्येतत् संसाधितं भवति। तर्हि ज्ञाने धर्मः भवति इति सिद्धं। तर्हि शब्दानुशासनं करणीयं, शब्दानुशासनस्य ज्ञानेन धर्मः उत्पन्नो भवति इत्येतत् सिद्धम्। तत्र इदानीं प्रश्नः, कथम् इमे शब्दाः ज्ञातव्याः? उक्तं शब्दानुशासनं करणीयं, कथं केन प्रकारेण इति इदानीं प्रश्नः। आं पृच्छन्तु विश्वनाथवर्याः। एतत् दृष्टान्तः भाष्यकारः दर्शयति कुत्र अस्ति महोदय? श्रुत्या किम्? किं कः दृष्टान्तः? यर्वाणस्तर्वाणो नाम ऋषयो बभूवुः इति वा अथवा हेलयो हेलयः? नाम यर्वाणो तर्वाण, यर्वाणस्तर्वाणो नाम ऋषयो बभूवुः इति अत्रैव अग्रिमभाष्ये वर्तते खलु। यद्यत्युच्यते आचारे नियमः इति 6-7 दृष्टान्तः भाष्यादेव श्रुत्या दर्शयति भाष्यकारः। यर्वाणो तर्वाणः इति ऋषयो बभूवुः इति काचित् कथा एवं हि श्रूयते इत्येवम् आरब्धं भाष्यकारैः। अतः तत्र आख्यायिका काचित् दर्शिता तावदेव। कथम् एतत् प्रमाणमिति चिन्तयामि। अर्थात् कश्चित् ऋषिः यर्वाणः अर्थात् तत्प्रदेशे तथा स्यात् खलु, एतस्य भाष्यस्य लेखनसान्दर्भिका कश्चित् दृष्टान्तः अपि भवितुमर्हति। यर्वाणः तर्वाणः इति दुष्टप्रयोगं कुर्वन्नपि सः ऋषिर्जातश्चेत् अपशब्दः खलु, यर्वाणः इति अपशब्दः, यद्वानः इति वक्तव्यमासीत्। परन्तु यर्वाणः इति प्रयुञ्जानः अपि यदि ऋषिर्जायेते तर्हि न केवलं दुष्टप्रयोगः किं दोषं जनयति इति वक्तुं न शक्यते। अतः दुष्टप्रयोगमात्रेण अधर्मः उत्पद्यते इति नास्ति इति सिद्धं खलु भवति। अतः वैदिके प्रयोगे अयं तैः वैदिके प्रयोगे दुष्टं न भाषितं, यद्वानः तद्वानः इत्येव प्रयुञ्जते, तस्मात् दोषः न प्राप्तः। लौकिके प्रयोगे कदाचित् दुष्टप्रयोगेनापि
दोषो नास्ति। अतः वक्तव्यं किमस्ति, आचारे नियमः हेलयो हेलयः इति यः दृष्टान्तः सः यागविषयकः न तु लौकिकप्रयोगविषयकः इति वक्तव्यमस्ति भाष्यकारेण। अतः लौकिकप्रयोगमात्रेण अर्थात् लौकिकप्रयोगेण धर्मम् अधर्मं वदति इति पूर्वपक्षेण पृष्टमासीत्। नास्ति, सः लौकिकप्रयोगविषयकः नास्ति, सः याज्ञिकप्रयोगविषयकः। अतः प्रयोगे धर्मं वदति वेदः इति भवता यदुक्तं तत् सम्यक् न इति प्रतिपाद्यते। तत्र दृष्टान्तः अर्थात् ज्ञाने धर्मः इत्यत्र यः तृतीयः प्रश्नः पृष्टः अर्थात् किम् आचारे नियमः वेदः वेदेन उच्यते इति यदुक्तं तद् नास्ति तथा इति प्रतिपादितं, विघटनं कृतं, पूर्वपक्षविघटनं। धन्यवादः महोदय। तर्हि कथमिमे शब्दाः ज्ञातव्याः? ज्ञातव्याः इति तु सिद्धं, शास्त्रप्रक्रियापूर्वकं ज्ञातव्याः। कथं ज्ञातव्याः? कः ज्ञापयति? केन प्रकारेण ज्ञापयति इति प्रश्नः। अस्तु, एवं कुर्मः, प्रतिपदं पाठयामः। गोरश्वः पुरुषः षष्ठी शकुनी मृगः ब्राह्मणः इत्येवं रूपेण प्रतिपदं पाठयामः। मया अवगमनसौकर्यार्थं भाष्ये पूर्वम् अपरम् एवं गम्यते। यद्यपि एतावत्पर्यन्तं षट्सप्ततिः तत्र पृष्ठसङ्ख्यायाम् आसम्, इदानीम् उपपञ्चाशत् समीपं गतः, अहं पृष्ठं गतः इदानीं। कथं तर्हि इमे शब्दाः प्रतिपत्तव्याः इति यदधिकरणमस्ति तत्र गतः। अतः किञ्चित् पौर्वापर्यं द्रष्टव्यं भवति। ज्ञाने सौकर्यं भवतु इति कृत्वा मया पूर्वम् अपरं च गम्यमानम्। इदानीम् 150 पृष्ठसङ्ख्या तत्र अस्मि पाठे। कथं पुनरिमे शब्दाः प्रतिपत्तव्याः? कथं तर्हि पाठनीयं? शब्दोपदेशः कर्तव्यः इत्युक्तं कथं करणीयं तत् इति प्रश्नः। तर्हि अर्थात् व्याकरणशास्त्रं शब्दानुशासनं कथं रचनीयम् इति प्रश्नः। तत्र प्रथमतया प्रश्नार्थं प्रतिपदपाठः क्रियताम्। अथैतस्मिन् शब्दोपदेशे सति किं शब्दानां प्रतिपत्तो प्रतिपदपाठः कर्तव्यः? गौरश्चः पुरुषो हस्ती शकुनी मृगः ब्राह्मणः इत्येवमादेश शब्दाः किं पठनीयाः इति प्रश्नः। प्रतिपदपाठः इत्युक्ते पदं पदम् उच्चार्य क्रियमाणः पाठः प्रतिपदपाठः। तर्हि इमे साधुशब्दाः भवन्ति इति सर्वान् शब्दान् एकत्र संगृह्य स्थापयामि वा इति प्रश्नः। अतः प्रतिपदपाठः कर्तव्यो वा इति पृष्टे नास्ति, प्रतिपदपाठः कर्तुं न शक्यते। अनभ्युपायः एषः शब्दानां प्रतिपत्तो प्रतिपदपाठः। अनभ्युपायः इत्यनेन अनभिप्रेतः अभिप्रायः, असाधु उपायः। अनभ्युपायः उपायः भवितुं नार्हति, न अभ्युपायः अनभ्युपायः। एषः शब्दानां प्रतिपत्तो प्रतिपदपाठः। प्रतिपदपाठः इति अयं शब्दज्ञानार्थम् उपायः भवितुं नार्हति। किमर्थं भवितुं नार्हति? शक्यते खलु सर्वान् शब्दान् पाठयामश्चेत् अवगम्यते खलु इति पृष्टे नास्ति, न शक्यते। कथं न शक्यते? एवं हि श्रूयते। बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं प्रतिपदोक्तानां शब्दानां शब्दपारायणं प्रोवाच नान्तं जगाम। मया ह्यः एतदुक्तमासीत्। बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं, ज्योतिषः वर्षसहस्रम्, अस्माकमपि न, ज्योतिषाम् अर्थात् इदानीं देवानां वर्षसहस्रं प्रतिपदोक्तानां शब्दानां शब्दपारायणं प्रोवाच। तावन्त कालं प्राठितवान् चेदपि नान्तं जगाम। बृहस्पतिश्च वक्ता इन्द्रश्चाध्येता। दशवारं वक्तव्यं नास्ति, एकवारम् उच्यते चेत् अलं। तथा गृहीता सः इन्द्रः, वक्ता च बृहस्पति, तथापि नान्तं जगाम। कालः कः? दिव्यं वर्षसहस्रम् अध्ययनकालः, अथापि नान्तं जगाम। किं पुनरद्यत्वे? यः सर्वथा चिरञ्जीवति वर्षशतं जीवति। अत्यन्तम् अधिकः आयुः वर्षशतं। चतुर्भिश्च वर्षशतं जीवति इत्युक्ते पूर्णायुः इत्यत्र आशयः। तद् पंचविंशत्यधिकशतं वा किमपि वर्षाणि भवन्ति खलु पूर्णायुः इति।
अर्थात सर्वग्रहस्थितीनां पूर्णतया परिसमाप्तिः पूर्णायुः तावत् कदाचित् जीवितुम् अर्हति। अर्थात् एतत् प्रायशः इति वादेन सर्वथा यः चिरञ्जीवति सः वर्षशतं जीवति। तर्हि विद्या च चतुर्भिः प्रकारैः उपयुक्ता भवेत्। आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। तर्हि एतैश्चतुर्भिः प्रकारैः विद्या उपयुक्ता भवेत्। परन्तु अयमिदानीम् आजीवनम् उपविश्य शब्दान् पठति चेदपि शब्दपाठः न स्यात्। अत्र च अस्य आयुः आगमकालेनैव पर्युपयुक्तः स्यात्। अतः आगमार्थं ज्ञानार्थमेव पूर्णतया आयुः समाप्तः स्यात्। अतः इतरत्रयं स्वाध्यायकालो वा, प्रवचनकालो वा, व्यवहारकालो वा एतस्य जीवने कदापि नैव आगच्छेत् इति क्लेशः सञ्जायते। तस्मात् प्रतिपदपाठः कर्तुं न शक्यते। आगमकालः इत्यनेन अध्ययनकालः, आचार्याणां सन्निधौ उच्चारणानुच्चारणेन वा कथञ्चित् अध्ययनकालः। स्वाध्यायकालः इत्युक्ते अभ्यसनं, मननकालः। प्रवचनकालः इत्युक्ते अनेन अन्यस्य कृते अध्यापनकालः। व्यवहारकालः इत्युक्ते यागाद्यदु अनुष्ठानकालः। तर्हि एवं चतुर्भिः प्रकारैः एतज्ज्ञानम् उपयुक्तं भवेत्। परन्तु इदानीं शतमायुः अस्य अध्ययने एव समाप्येत। तस्मात् प्रतिपदपाठस्तु कर्तुं न शक्यते इति। अस्तु, तर्हि भवान् प्रतिपदपाठं न अङ्गीकरोति, कथं तर्हि करणीयम् इति पृष्टे कथं तर्हि इमे शब्दाः प्रतिपत्तव्याः, प्रतिपत्तिः ज्ञानं कथं ज्ञातव्याः भोः इति पृष्टे के शब्दाः लोके प्रयुज्यमानाः गावादयः शब्दाः, लौकिकाः वैदिकाश्च शब्दाः कथं प्रतिपत्तव्याः इति पृष्टे उत्सर्गापवादवत् लक्षणम् प्रवर्तनीयम्। उत्सर्ग सामान्य विशेषभावेन लक्षणं किञ्चित् करणीयम्। एवं रूपेण सामान्यम्, एवं रूपेण विशेषः, विशेष सामान्य भावेन विचारः प्रतिपाद्यः, येन लघुना उपायेन सिद्धं भवति। प्रतिपदपाठस्तु कर्तुं न शक्यते। सामान्य विशेषणं प्रवर्तनीयम्। येनाल्पेन यत्नेन महतः महतः शब्दोगान् प्रतिपद्येरन् किं पुनस्तत् उत्सर्ग अपवाद। उत्सर्गः सामान्य विशेषः इत्युक्ते सामान्यः उत्सर्गः, अपवादः इत्युक्ते विशेषः। तर्हि उत्सर्गापवाद भावेन किञ्चित् कृत्वा लघुना उपायेन कर्तुं शक्यम् इति उक्तम्। तर्हि उत्सर्गापवादः इत्युक्ते कथं जातीयकः उत्सर्गः, कथं जातीयकः अपवादः, कः कः कीदृशः उत्सर्गो नाम, उत्सर्गो नाम कः, अपवादो नाम कः इति पृष्टे प्रकारवचने जातीय किं प्रकारकः उत्सर्गः, कथं जातीयकः इत्यस्ति खलु। तर्हि किं प्रकारकः उत्सर्गः, किं प्रकारकः अपवादः, कीदृशः इति प्रश्नः। तदा उत्तरं दर्शयति सामान्येन उत्सर्गः कर्तव्यः। यथा कर्मणि अण्, कर्मणि उपपदे सर्वेषां धातूनां कृते अण् प्रत्ययो भवति। कुम्भं करोति इति कुम्भकारः, कृ धातोः अण् प्रत्ययः। सामान्येन कुम्भमिति कर्मणि उपपदे कृ धातोः अण् प्रत्ययो भवति। कृ इति कश्चित् धातुः। तस्मात् सामान्येन उत्सर्गः कर्तव्यः। तस्य विशेषेण अपवादः वक्तव्यः। तस्य इत्युक्ते यस्य यमुद्दिश्य सामान्यः कृतः तस्यैव विशेषेण अपवादः कर्तव्यः। यथा आतोनुपसर्गे कः, आकारान्तः धातुः चेत् अनुपसर्गः, तदानीम् अण् प्रत्ययः न कर्तव्यः, किन्तु क इति प्रत्ययः कर्तव्यः। यथा गां ददाति इति गोदः इति करणीयम्। कथं, दा इति धातुः, गां इति कर्मणि उपपदः, आकारान्तः अयं धातुः इति कृत्वा कर्मणि उपपदे धातुमात्रस्य विहितः अण् तं बाधित्वा उत्सर्गं बाधित्वा अपवादः अयं कप् प्रत्ययः कर्तव्यः। अन्यथा गोदायः इति रूपं स्यात्, गोदः इति रूपं करणीयम्। कथं करणीयम्, आतोनुपसर्गे कः इत्यनेन कप् प्रत्ययः कर्तव्यः। इत्येवं सामान्य विशेषभावेन किं करणीयम्, उत्सर्गापवादौ निर्णीय तादृशं लक्षणं करणीयं येन अल्पेन यत्नेन अस्माभिः किं कर्तुं शक्यते, व्याकरणस्य सिद्धिः कर्तुं शक्यते।
व्याकरणं नाम शब्दानुशासनं कर्तुं शक्यते। तस्मात् उत्सर्गापवादः कर्तव्यः न तु प्रतिपदपाठः इत्येवं प्रतिपदपाठस्य निराकरणं कृत्वा कथं पाठः कर्तव्यः, कथं शास्त्रं रचनीयम् इत्येतत् साधितम्। तर्हि अद्यत्वे के शब्दाः ज्ञातव्याः, अनन्तरं ज्ञानेन धर्मो वा प्रयोगेण धर्मो वा, तर्हि शब्दज्ञानं केन प्रकारेण करणीयं, केन रूपेण इदं शास्त्रं रचनीयम् इति विचारत्रयं सम्प्राप्तकालावधौ उक्तम्। प्रश्नाः सन्ति चेत् प्रष्टुं शक्याः।